ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं रायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। अथ इदानीं योगफलम् उच्यते। युञ्जन्नैवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। युञ्जन् समाधानं कुर्वन् एवं यत यतोक्तेन विधानेन सदा आत्मानं सर्वदा योगी नियतमानसः नियतं संयतं मानसं मनः यस्य सः अयं नियतमानसः शान्तिम् उपरतिं निर्वाणपरमां निर्वाणमोक्षं तत् परमा निष्ठा यस्याः शान्तेः सा निर्वाणपरमा तां निर्वाणपरमां मत्संस्थां मदधीनाम् अधिगच्छति प्राप्नोति। इदानीं योगिनः आहारादिनियमः उच्यते। नात्यस्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। न अत्यश्नतः आत्मसम्मितमन्न परिणाम अतीत्याश्नतः अत्यश्नतः न योगः अस्ति न च एकान्तम् अनश्नतः योगः अस्ति। यदुह वा आत्मसम्मितमन्नं तदवति तन्न हिनस्ति यद्भूयः हिनस्ति तत्तत् कनीयः अन्नं न तदवति इति श्रुतेः। तस्मात् योगी न आत्मसम्मितात् अन्नात् अधिकं न्यूनं वा अश्नीयात्। अथवा योगिनः योगशास्त्रे परिपठितात् अन्नपरिमाणात् अतिमात्रमश्नतः योगः नास्ति। उक्तं हि अर्धं सव्यञ्जनान् सव्यञ्जन अन्नस्य सव्यञ्जनान्नस्य तृतीयम् उदकस्य च वायोः सञ्चरणार्थं तु चतुर्थम् अवशेषयेत् इत्यादि परिमाणम्। तथा न च अतिस्वप्नशीलस्य योगः भवति नैव च अतिमात्रं जाग्रतः भवति च अर्जुन। कथं पुनः योगः भवति इति उच्यते। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। युक्ताहारविहारस्य आह्रियते इति आहारः अन्नं विहरणं विहारः पादक्रमः। युक्तौ नियतपरिमाणौ यस्य सः युक्ताहारविहारः तस्य तथा युक्तचेष्टस्य युक्ता नियता चेष्टा यस्य कर्मसु तस्य तथा
युक्तस्वप्नावबोधस्य युक्तौ स्वप्नश्च अवबोधश्च तौ नियतकालौ यस्य तस्य युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगिनः योगः भवति दुःखः दुःखानि सर्वाणि हन्ति इति दुःखः सर्वसंसार दुःखक्षयकृत् योगः भवति इत्यर्थः। अथ अधुना कदा युक्तः भवति इति उच्यते। यदा विनियतं चित्तम् आत्मन्येवावतिष्ठति निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा। यदा विनियतं विशेषेण नियतं संयतम् एकाग्रताम् आपन्नं चित्तं हित्वा बाह्यार्थचिन्ताम् आत्मन्येव केवले अवतिष्ठते स्वात्मनि स्थितिं लभते इत्यर्थः। निःस्पृहः सर्वकामेभ्यः निर्गताः दृष्टादृष्टविषयेभ्यः स्पृहा तृष्णा यस्य योगिनः सः युक्तः समाहितः इति उच्यते। तदा तस्मिन् काले तस्य योगिनः समाहितं यत् चित्तं तस्य उपमा उच्यते। यदा दीपो निवातस्थः नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपः प्रदीपः निवातस्थः निवाते वातवर्जिते देशे स्थितः न इंगते न चलति सा उपमा उपमीयते अनया इति उपमा योगज्ञैः चित्तप्रचारदर्शिभिः स्मृता चिन्तिता योगिनः यतचित्तस्य संयतान्तःकरणस्य युञ्जतः योगम् अनुतिष्ठतः आत्मनः समाधिम् अनुतिष्ठतः इत्यर्थः। एवं योगाभ्यासबलादेकाग्रीभूतं निवातप्रदीपकल्पं सत् यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति यत्र यस्मिन् काले उपरमते चित्तम् उपरतिं गच्छति निरुद्धं सर्वतः निवारितप्रचारं योगसेवया योगानुष्ठानेन यत्र चैव यस्मिंश्च काले आत्मना समाधिपरिशुद्धेन अंतःकरणेन आत्मानं परं चैतन्यं ज्योतिस्वरूपं पश्यन् उपलभमानः स्वे एव आत्मनि तुष्यति तुष्टिं भजते किंच सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः सुखम् आत्यन्तिकम् अत्यन्तम् एव भवति इति आत्यन्तिकम् अन अनन्तम् इत्यर्थः यत् तद् बुद्धिग्राह्यं बुद्ध्या एव इन्द्रिय निरपेक्षया गृह्यते इति बुद्धिग्राह्यम् अतीन्द्रियम् इन्द्रियगोचरातीतम् अविषयजनितम् इत्यर्थः वेत्ति तत् ईदृशम् सुखम् अनुभवति यत्र यस्मिन् काले न च एव अयं विद्वान् आत्मस्वरूपे स्थितः तस्मात् नैव चलति तत्त्वतः तत्त्वस्वरूपात् न प्रच्यवते इत्यर्थः किंच यं लब्ध्वा चापरं लाभं
मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते। यं लब्ध्वा, यम आत्मलाभं लब्ध्वा प्राप्य च अपरम अन्यत् लाभं लाभान्तरं तत् अधिकम् अस्ति इति न मन्यते, न चिन्तयति। किंच यस्मिन् आत्मतत्त्वे स्थितः दुःखेन शस्त्रनिपातादिलक्षणेन गुरुणा महता अपि न विचाल्यते। यत्रोपरमते इत्याद्यारभ्य यावद्भिः विशेषणैः विशिष्टः आत्मावस्थाविशेषः योगः उक्तः तं विद्यात् दुःखसंयोग वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यः योगो निर्विण्णचेतसा। तं विद्यात् विजानीयात् दुःखसंयोगवियोगं दुःखैः संयोगः दुःखसंयोगः तेन वियोगः दुःखसंयोगवियोगः तं दुःखसंयोगवियोगं योगः इति एव संज्ञितं विपरीतलक्षणेन विद्यात् विजानीयात् इत्यर्थः। योगफलम् उपसंहृत्य पुनरन्वार पुनः अन्वारंभेण योगस्य कर्तव्यता उच्यते। निश्चयानिर्वेदयोः योगसाधनत्वविधानार्थं सः यथोक्तफलः योगः निश्चयेन अध्यवसायेन योक्तव्यः। अनिर्विण्णचेतसा न निर्विण्णम् अनिर्विण्णम् किं तत् चेतः तेन निर्वेदरहितेन चेतसा चित्तेन इत्यर्थः। किंच संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः। संकल्प प्रभवान, संकल्पः प्रभवः येषां कामनां ते संकल्प प्रभवाः कामाः तान् त्यक्त्वा परित्यज्य सर्वान् अशेषतः निर्लेपेन किंच मनसा एव विवेकयुक्तेन इन्द्रियग्रामम् इन्द्रियसमुदायं विनियम्य नियमनं कृत्वा समन्ततः समन्तात् शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किंचिदपि चिन्तयेत्। शनैः शनैः न सहसा उपरमेत् उपरतिं कुर्यात् कया बुद्ध्या किं विशिष्टया धृतिगृहीतया धृत्या धैर्येण गृहीतया धृतिगृहीतया धैर्येण युक्तया इत्यर्थः। आत्मसंस्थम आत्मनि संस्थितम आत्मा एव सर्वं न ततः अन्यत् किंचिदस्ति इति एवं आत्मसंस्थं मनः कृत्वा न किंचिदपि चिन्तयेत्। एषः योगस्य परमः विधिः। तत् तत्र एवं आत्मसंस्थं मनः कर्तुं प्रवृत्तः योगी यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततस्नियम्यैतत् आत्मन्येव वशं नयेत्। यतः यतः यस्माद् यस्मात् निमित्तात् शब्दादेः निश्चरति निर्गच्छति स्वभावदोषात् मनः चञ्चलम् अत्यर्थं चलम् अतः एव अस्थिरम्। ततः ततः तस्मात् तस्मात् शब्दादेः निमित्तात् नियम्य तत् तत् निमित्तं याथात्म्य निरूपणे निरूपणेन आभासीकृत्य वैराग्य भावनया च एतत् मनः
आत्मनि एव वशं नयेत् आत्मवश्यताम् आपादयेत् एवं योगाभ्यासबलात् योगिनः आत्मन्येव प्रशाम्य मनः प्रशाम्यति मनः प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतं ब्रह्मभूतमकल्मषम् प्रशान्तमनसं प्रकर्षेण शान्तं मनः यस्य सः प्रशान्तमनः तं प्रशान्तमनसं हि येनं योगिनं सुखम् उत्तमं निरतिशयम् उपैति उपगच्छति शान्तरजसं प्रक्षीण मोहादिक्लेशरजसम् इत्यर्थः ब्रह्मभूतं जीवनमुक्तं ब्रह्मैव सर्वम् इत्येवं निश्चयवन्तं ब्रह्मभूतम् अकल्मषं धर्माधर्मादिवर्जितम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते युञ्जन् एवं यथोक्तेन क्रमेण योगी योगान्तराय वर्जितः सदा सर्वदा आत्मानं विगतकल्मषं विगतपापः सुखेन अनायासेन ब्रह्म संस्पर्शं ब्रह्मणा परेण संस्पर्शः यस्य तत् ब्रह्म संस्पर्शं सुखम् अत्यन्तम् अन्तम् अतीत्य वर्तते इति अत्यन्तम् उत्कृष्टं निरतिशयम् अश्नुते व्याप्नोति इदानीं योगस्य तत्फलं ब्रह्मैकत्वदर्शनं सर्वसंसारविच्छेदकारणं तत् प्रदर्श्यते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः सर्वभूतस्थं सर्वेषु भूतेषु स्थितं स्वम् आत्मानं सर्वभूतानि च आत्मनि ब्रह्मादीनि स्तम्भपर्यन्तानि च सर्वभूतानि आत्मनि एकतां गतानि ईक्षते पश्यति योगयुक्तात्मा समाहितान्तःकरणः सर्वत्र समदर्शनः सर्वेषु ब्रह्मादिस्थावरान्तेषु विषमेषु सर्वभूतेषु समं निर्विशेषं ब्रह्मात्मैकत्वविषयं दर्शनं ज्ञानं यस्य सः सर्वत्र समदर्शनः एतस्य आत्मैकत्वदर्शनस्य फलमुच्यते यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति यः मां पश्यति वासुदेवं सर्वस्य आत्मानं सर्वत्र सर्वेषु भूतेषु सर्वं च ब्रह्मादिभूतजातं मयि सर्वात्मनि पश्यति तस्य एवम् आत्मैकत्वदर्शिनः अहम् ईश्वरः न प्रणश्यामि न परोक्षतां गमिष्यामि स च मे न प्रणश्यति स च विद्वान् मम वासुदेवस्य न प्रणश्यति न परोक्षः भवति तस्य च मम एकात्मकत्वात् स्वात्मा हि नाम आत्मनः प्रियः एव भवति यस्माच्च अहमेव सर्वात्मैकत्वदर्शी इति एतत् पूर्वश्लोकार्थं सम्यक् दर्शनम् अनूद्य तत्फलं मोक्षः अभिधीयते सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते सर्वथा सर्वप्रकारैः वर्तमानोऽपि सम्यग्दर्शी योगी मयि
वैष्णवे परमे पदे वर्तते नित्यमुक्तः एव सः न मोक्षं प्रति केनचित् प्रतिबध्यते इत्यर्थः। किंच अन्यत् आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। आत्मौपम्येन आत्मा स्वयमेव उपमीयते अनया इति उपमा तस्याः आ उपमायाः भावः। औपम्यं तेन आत्मौपम्येन सर्वत्र सर्वभूतेषु समं तुल्यं पश्यति यः अर्जुनः अर्जुनः अर्जुन सः च किं समं पश्यति इत्युच्यते। यथा मम सुखम् इष्टं तथा सर्वप्राणिनां सुखम् अनुकूलम्। वा शब्दः चार्थे। यदि वा यच्च दुःखं मम प्रतिकूलम् अनिष्टं तथा यथा सर्वप्राणिनां दुःखम् अनिष्टं प्रतिकूलम् इति एवम् आत्मौपम्येन सुखदुःखे अनुकूल प्रतिकूले तुल्यतया सर्वभूतेषु समं पश्यति न कस्यचित् प्रतिकूलम् आचरति अहिंसकः इत्यर्थः। यः एवं अहिंसकः सम्यक् दर्शननिष्ठः सः योगी परमः उत्कृष्टः मतः अभिप्रेतः सर्वयोगिनां मध्ये। एतस्य यथोक्तस्य सम्यक् दर्शनलक्षणस्य योगस्य दुःखसम्पाद्यताम् आलक्ष्य शुश्रूषुं शुश्रूषुः ध्रुवं तत् प्राप्त्युपायम् अर्जुनः उवाच। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। यः अयं योगः त्वया प्रोक्तः साम्येन समत्वेन हे मधुसूदन एतस्य योगस्य अहं न पश्यामि नोपलभे चञ्चलत्वात् मनसः। किं स्थिराम् अचलां स्थितिं प्रसिद्धम् एतत् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। चञ्चलं हि मनः कृष्णः इति कृषते विलेखनार्थस्य रूपम्। भजन भक्तजन क्षम्यतां भक्तजन पापादि दोषाकर्षणात् कृष्णः तस्य समबुद्धिः। हे कृष्ण हि यस्मात् मनः चञ्चलं न केवलम् इत्यर्थः चञ्चलं प्रमाथी च प्रमथनशीलं प्रमथनाति शरीरम् इन्द्रियाणि च विक्षिपत् सत् परवशीकरोति किंच बलवत् प्रबलं न केनचित् नियन्तुं शक्यं दुर्निवारत्वात् किंच दृढं तन्तुनागवत् अच्छेद्यम्। तस्य एवं भूतस्य मनसः अहं निग्रहं निरोधं मन्ये वायोः इव। यथा वायोः दुष्करः निग्रह ततः अपि दुष्करं मन्ये इत्यभिप्रायः। श्रीभगवानुवाच एवं एतत् यथा ब्रवीषि। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। असंशयं नास्ति संशयः मनः दुर्निग्रहं चलम् इत्यत्र हे महाबाहो किन्तु अभ्यासेन तु अभ्यासः नाम चित्तभूमौ
कस्याचित् समानप्रत्ययावृत्तिः चित्तस्य वैराग्येण वैराग्यं नाम दृष्टादृष्टेष्टभोगेषु दोषदर्शनाभ्यासात् वैतृष्ण्यं तेन च वैराग्येन गृह्यते विक्षेपरूपः प्रचारः चित्तस्य एवं तत् मनः गृह्यते निगृह्यते निरुध्यते इत्यर्थः यः पुनः असंयतात्मा तेन असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः असंयतात्मना अभ्यास वैराग्याभ्याम असंयतः आत्मा अंतःकरणं यस्य सः अयम् असंयतात्मा तेन असंयतात्मना योगो दुष्प्रापः दुःखेन प्राप्यते इति मे मतिः यस्तु पुनः वश्यात्मा अभ्यास वैराग्याभ्याम वश्यत्वम् आपादितः आत्मा मनः यस्य सः वश्यात्मा तेन वश्यात्मना तु यतता भूयः अपि प्रयत्नं कुर्वता शक्यः अवाप्तुं योगः उपायतः यथोक्तादुपायात् तत्र योगाभ्यासाङ्गी योगाभ्यासाङ्गीकरणे करणेन इहलोक परलोक प्राप्तिनिमित्तानि कर्माणि सन्न्यस्तानि योगसिद्धिफलं च मोक्षसाधनं सम्यक् दर्शनं न प्राप्तम् इति योगी योगमार्गात् मरणकाले चलितचित्तः इति तस्य ना नाशम् अशक्यः अर्जुन अर्जुनः उवाच अर्जुन उवाच अयति श्रद्धयोपेतः योगाच्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति अयति हि अप्रयत्नवान् योगमार्गे श्रद्धया आस्तिक्य बुद्ध्या च उपेतः योगात् अंतःकाले च चलितं मानसं मनः यस्य सः चलितमानसः भ्रष्टस्मृतिः सः अप्राप्य योग संसिद्धिं योगफलं सम्यक् दर्शनं कां गतिं हे कृष्ण गच्छति कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि कश्चित् किं न उभय विभ्रष्टः कर्म मार्गात् योग मार्गाच्च विभ्रष्टः सन् छिन्नाभ्रमिव नश्यति किं वा न नश्यति अप्रतिष्ठः निराश्रयः हे महाबाहो विमूढ़ः सन् ब्रह्मणः पथि ब्रह्म प्राप्ति मार्गे एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते एतत् मे मम संशयं कृष्ण छेत्तुम् अपनेतुम् अर्हसि अशेषतः त्वदन्यः त्वत्तः अन्यः ऋषिः देवः वा छेत्ता नाशयिता संशयस्य अस्य न हि यस्मात् उपपद्यते न संभवति अतः त्वमेव छेत्तुम् अर्हसि इत्यर्थः श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति हे पार्थ नैव इह लोके नामुत्र परस्मिन् वा लोके विनाशः तस्य विद्यते नास्ति नाशः नाम पूर्वस्मात् हीनजन्म प्राप्तिः सह योगभ्रष्टस्य नास्ति न हि यस्मात् कल्याणकृत् शुभकृत् कश्चित् दुर्गतिं
कुत्सितां गतिं हेतात तनोति आत्मानं पुत्ररूपेण इति पिता तातः उच्यते। पिता एव पुत्रः इति पुत्रोऽपि तातः उच्यते। शिष्यः अपि पुत्रः उच्यते। यतो वा न गच्छति। किं तु अस्य भवति? प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। योगमार्गे प्रवृत्तः सन्न्यासी सामर्थ्यात् प्राप्य गत्वा पुण्यकृताम् अश्वमेधादियाजिनां लोकान् तत्र च उषित्वा वासमनुभूय शाश्वतीः नित्याः समाः संवत्सरान् तद्भोगक्षये शुचिनां यतोक्तकारिणां श्रीमतां विभूतिमतां गेहे गृहे योगभ्रष्टः अभिजायते। अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। अथवा श्रीमतां कुलात् अन्यस्मिन् योगिनाम् एव दरिद्राणां कुले भवति जायते धीमतां बुद्धिमताम्। एतत् हि जन्म यत् दरिद्राणां योगिनां कुले दुर्लभतरं दुःखलभ्यतरं पूर्वमपेक्ष लोके जन्म यत् ईदृशं यथोक्तविशेषणे कुले यस्मात् तत्र तं बुद्धिसंयोगात् लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। तत्र योगिनां कुले तं बुद्धिसंयोगं बुद्ध्या संयोगं बुद्धिसंयोगं लभते पौर्वदेहिकं पूर्वस्मिन् देहे भवं पौर्वदेहिकं यतते च प्रयत्नं च करोति ततः तस्मात् पूर्वकृतात् संस्कारात् भूयः बहुतरं संसिद्धौ संसिद्धिनिमित्तं हे कुरुनन्दन कथं पूर्वदेह बुद्धि संयोगः इति तदुच्यते। पूर्वाभ्यासेन तेनैव ह्रियते शवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। यः पूर्वजन्मनि कृतः अभ्यासः सः पूर्वाभ्यासः तेनैव बलवता ह्रियते संसिद्धौ हि यस्मात् अवशः अपि सः योगभ्रष्टः। न कृतं चेत् योगाभ्यासजात् संस्कारात् बलवत्तरम् अधर्मादिलक्षणं कर्म तदा योगाभ्यासजनितेन संस्कारेण ह्रियते। अधर्मश्चेत् बलवत्तरः कृतः तेन योगजः अपि संस्कारः अभिभूयते एव। तत्क्षये तु योगजः संस्कारः स्वयमेव कार्यम् आरभते न दीर्घकालस्थस्यापि विनाशः तस्य अस्ति इत्यर्थः। अतः जिज्ञासुरपि योगस्य स्वरूपं ज्ञातुम् इच्छन्नपि योगमार्गे प्रवृत्तः सन्न्यासी योगभ्रष्टः सामर्थ्यात् सह अपि शब्दब्रह्मः फलम् अतिवर्तते अतिक्रामति अपाकरिष्यति किमुत बुद्धा यः योगं तन्निष्ठः अभ्यासं कुर्यात्। कुतश्च योगित्वं श्रेयः इति प्रयत्नाद्यतमानस्तु योग योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परांगतिम्। प्रयत्नात् यतमानः अधिकं यतमानः इत्यर्थः। तत्र योगी विद्वान् संशुद्ध किल्बिषः विशुद्ध किल्बिषः संशुद्ध पापः अनेक जन्म संसिद्धः अनेकेषु जन्मेषु किंचित किंचित संस्कार जातम् उपचित्य
तेन उपचितेन अनेक जन्म कृतेन संसिद्धः अनेक जन्म संसिद्धः ततः लब्ध सम्यक् दर्शनः सन् याति परां प्रकृष्टां गतिं यस्मादेव तस्मात् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन। तपस्विभ्यः अधिकः योगी ज्ञानिभ्यः अपि ज्ञानम् अत्र शास्त्रार्थ पाण्डित्यम् तद्वद् तद्वद्भ्यः अपि मतः ज्ञातः अधिकः श्रेष्ठः इति। कर्मिभ्यः अग्निहोत्रादि कर्म तद्वद्भ्यः तद्वद् तद्वद्भ्यः अधिकः योगी विशिष्टः यस्मात् तस्मात् योगी भव अर्जुन। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। योगिनामपि सर्वेषां रुद्रादित्यादिध्यानपराणां मध्ये मद्गतेन मयि वासुदेवे समाहितेन अंतरात्मना अंतःकरणेन श्रद्धावान् श्रद्दधानः सन् भजते सेवते यः मां समे मम युक्ततमः अतिशयेन युक्तः मतः अभिप्रेतः इति। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यान योगो नाम षष्ठोऽध्यायः इति। श्रीमत् परमहंस परिव्राजक आचार्य पूज्यपाद श्री शंकर भगवता कृतौ श्रीमद् भगवद्गीता भाष्ये अध्यास योग अध्यास योगः नाम षष्ठः अध्यायः। ओम शांति शांति शांति।